उदयेत शत्रव पराजिता सोपर्यन्ताङ्ग्रो आम् अंजलिसुताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् आं ह्रीं ह्रौं ॐ क्लीं ऐं ह्रां ह्रं क्लीं क्लीं यस्ते मन्यो विदद्वज्रदायका एहि आं ह्रीं ह्रं क्लीं क्लीं हरिमर्कटा ह्रीं ह्रीमर्कटाय स्वाहा क्रों क्रों अश्वायुधाकम श्रीं ह्रीं तर्करं क्लीं क्लीं प्रियन्दधारा उदयेत शत्रवः पराजिता शोभनयन्ताङ्ग्रो आम् अंजलिसुताय विद्महे वायुपुत्राय धीमहि ह्रीं तन्नो हनुमत् प्रचोदयात् क्रों ह्रं क्लीं क्लीं अवब्रह्मद्विषोजिः अतः मया कृतेन तन्निमित्तेन वीरहनुमान् महामन्त्र संपुटिसहित श्रीमन्युसूक्त पादाच्च अनुलोम विलोम पारायणेन भगवान् सर्वात्मकः वीरहनुमान् देवता सहित महामन्युसूक्त देवता सुप्रीतो सुप्रसन्नो वरदो भवतु एतत्फलं भगवतार्पणमस्तु।